నా పేరు జోస్విక. మా అమ్మ పేరు శైలత. మా నాన్నగారి పేరు లీల. నా టీచర్ గారి పేరు మల్లేశ్వరి. ఈరోజు నేను 16 చాప్టర్ చెప్తున్నాను. ఓం శ్రీ పరమాత్మనే నమః. శ్రీమద్ భగవద్గీత అథ షోడశోऽధ్యాయः दैवासुर संपद्विभाग योगः. श्री भगवानुवाच अभयं सत्त्वशं शुद्धिः ज्ञानयोगो व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपार्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनं दयाभूतेष्वलोलुप्त्वं माधवं श्रीरचापलम् तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानस्य क्रोधः पारस्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबन्धाय सुरीमता मास च सम्पदं दैवीम् अभिजातोऽसि पाण्डव भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पाठ मे शृणु प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहेतुकम् एतां दृष्टिमवस्तभ्य नस्तात्मनोऽल्पबुद्धयः प्रभवन्त्युग्रकर्मणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं लम्बामानमदान्विताः मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्तामपरमेयाञ्च प्रलयन्तामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशस्तैर्बद्धाः कामक्रोधपरायणाः निहन्ते कामभोगाटम् अन्यायेनातशाञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आद्यो बीजनवान् अस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः स्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तु व्यसूयकाः तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमसुभान् आसुरीष्वेव योनिषु आसुरीन्योनिमापन्नाः मुदा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतद्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिम् यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न सत्सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणं ते कार्यकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर संपद्विभाग योगो नाम षोडशोऽध्यायः
ఓకే. వెరీ గుడ్ అమ్మా. బాగా చెప్పావు జోష్విక. వెరీ గుడ్. వెరీ, వెరీ, వెరీ గుడ్. కీప్ ఇట్ అప్. థ్యాంక్ ఇలానే యూ. చెప్పాలి. ఓకేనా? అన్ని చాప్టర్స్ కూడా. ఓకే. జై గురుదత్త మేడం.